ऋणस्वीकर्तुः अवस्था। नरसिंहः कश्चन ग्रामाधिकारी। सः ग्रामस्य मध्ये स्थितस्य अश्वत्थवृक्षस्य अधः उपविश्य न्यायनिर्णयं करोति स्म। तस्य निर्णयः निष्पक्षपातसहितः भवति इति जनाः वदन्ति स्म। कदाचित् हीरालालः नाम कश्चन कुसीदवणिक् तत्समीपम् आगत्य अवदत्, श्रीमन्, कष्टे पतितः अस्मि इति। किं कष्टं भवतः इति पृष्टवान् ग्रामाधिकारी। हीरालालः अवदत्, पार्श्वग्रामे शङ्करः नाम कश्चन जनः अस्ति। वर्षद्वयात् पूर्वं सः मत्तः 700 रूप्यकाणि ऋणरूपेण स्वीकृतवान् आसीत्। अद्यावधि तेन न वृद्धिः दत्ता न वा ऋणं प्रत्यर्पितम्। सः ऋणं प्रत्यर्पयितुं न इच्छति इति भाति। अतः भवता एव तद्धनं प्रतिदापनीयम् इति। एतत् श्रुत्वा ग्रामाधिकारी भटम् आदिष्टवान् यत् शङ्करम् अद्यैव अत्र आनयतु इति। सः भटः शङ्करस्य गृहं गत्वा ग्रामाधिकारिणः आदेशं निवेद्य शङ्करेण सह ततः प्रस्थितवान्। स च मध्याह्नकालः, घोरः आतपः आसीत्। अतः सः भटः मध्ये मार्गम् उक्तवान्, महान् आतपः, अतः वृक्षस्य अधः स्थित्वा किञ्चित् विश्रान्तिसुखम् अनुभूय अग्रे गच्छाम इति। एतत् श्रुत्वा शङ्करः आतङ्कमिश्रितस्वरेण उक्तवान्, वृक्षस्य अधः स्थितः मास्तु। समीपे स्थितेषु ग्रामेषु वसद्भ्यः बहुभ्यः अहं ऋणं प्राप्तवान् अस्मि, किन्तु कस्यापि ऋणम् अद्यावधि न प्रत्यर्पितम्। तेषु कोऽपि यदि मां पश्येत् तर्हि ऋणप्रत्यर्पणप्रस्तावं कुर्यात् एव। अतः त्वरया अतः गच्छाम तावत् इति।